ओम यो वैतां ब्रह्मणो वेदामृतेनामृतां पुरीं तस्मै ब्रह्मज आयुकीर्तिं प्रजां ततुः शतं धीरवर्तमानस्य निममो भवति शतमिति शतं दीर्घमायुः मर्दयेन वर्धयन्ति शतमेन मेन शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः मर्दयेन वर्धयन्ति शतमेन मेन शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः रोचनो रोचमानः शोभनः शोभमानः कल्याणः अभिवस्त्रादेन स्तुतिः पूयमानाः अभिचन्द्रावस्तवेदविश्वामृतिनो देवसोमा यो वां विश्वं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अवां विश्वं पुष्पवान् प्रजावान् पशुवान् भवति अश्वदाय जगोदाय धनदाय महादने धनं मे जुषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अष्टशातुमाम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं चन्द्रसूर्याग्निधर्माभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतः सोमं धनस्य सोमिनो मह्यं ददातु सोमिने न क्रोधो न मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत सदा ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति गंगा पार्वती भ्रमराम्भा समेत मल्लिकार्जुन महास्वामी संपूर्ण अनुग्रहता सिद्धिरस्तु आयुरारोग्यैश्वर्याभिवृद्धिरस्तु इष्टार्थकाम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्धिरस्तु राजमुखे राजकीय सर्वत्र दिग्विजय फल सिद्धिरस्तु मरण सिद्धिरस्तु दीर्घ सुमंगले भव ओम प्रतिष्ठते भ्रमराम्भा मल्लिकार्जुन स्वामी देवता दिव्य प्रसाद सिद्धिरस्तु